श्रीपादश्रीवल्लभत्वं सदैव श्रीदत्त अस्मान् पाहिदेवा भावद्राप्य क्लेशान् सुकीर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते तन्नो मातात्मो पितापो अभिवस्नो दारायोगक्षेमकृत् सद्गुरुस्नो त्वं सर्वस्नो नो प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते पापं व्याधिम् आदिम् चैन्यं धीरिं क्लेशं संहरा आशु वर्ण्यो प्रादारं नो दीक्षा ईशास्तजूते घोरात् कष्टात् उद्धरास्मान् नमस्ते नान्यस्तारा न पिताता न भक्ता ततो देवतो शरण्यो दाता कुरु आत्रेय अनुग्रह पूर्णरागे घोरात् कष्टात् उद्धरास्मान् नमस्ते सर्वे प्रीतिं सन्मतिं देवभक्त्यो सत्सङ्गाप्यो देहि बुद्धिं च मृत्युं भावासक्त्यो चाभिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते शोकपञ्चकमे तद्यो लोकमङ्गलवर्धनो रथेत् निगतो भक्त्या तस्मै दत्तप्रियो भवेत्। ओम श्रीं ह्रीं क्लीं ग्लौं गंगणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गंगणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गंगणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गंगणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गंगणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गंगणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गंगणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गंगणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गंगणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। ओम ऐं ह्रीं श्रीं ऐं क्लीं सौः। ओम नमस्त्रिपुरसुन्दरी हृदयदेवी शिरोदेवी शिखादेवी कवचदेवी नेत्रदेवी अस्त्रदेवी कामेश्वरी भगमालिनी नित्यक्लिन्ने भेरुण्डे वह्निवासिनी महावज्रेश्वरी शिवदूती त्वरिते कुलसुन्दरी नित्ये नीलपताके विजये सर्वमङ्गले ज्वालामालिनी विचित्रे श्रीविद्ये दक्षिणामूर्तिमयी नारायणमयी ब्रह्ममयी सकमयी सनन्दमयी सनातनमयी सनत्कुमारमयी सनत्सुजातमयी वसिष्ठमयी शक्तिमयी पराशरमयी कृष्णद्वैपायनमयी भयमयी वैशम्पायनमयी जैनमयी स्वन्तमयी श्रीशुकमयी गौडपादमयी गोविन्दमयी श्री विद्याशंकरमयी पद्मावतमयी हस्तावकमयी टोटकमयी सुरेश्वरमयी विद्यारण्यमयी परमेष्टिगुरुश्री त्रैलोक्य मोहन चक्र स्वामिनी प्रकटयोगिनी अणिमा सिद्धे लघिमा सिद्धे महिमा सिद्ध ईसित्व सिद्धे वसित्व सिद्धे प्राकाम्य सिद्धे भुक्ति सिद्ध इच्छा सिद्धे प्राप्ति सिद्धे सर्वकाम सिद्धे ब्राह्मी माहेश्वरी कौमारी वैष्णवी वाराही माहेन्द्री चामुण्डे महालक्ष्मी सर्वसंक्षोभिणी सर्वविद्राविणी सर्वाकर्षिणी सर्ववशंकरी सर्वोन्मादिनी सर्वमहांकुशे सर्वखेचरी सर्वबीजे सर्वयोने सर्वत्रिखंडे त्रिपुरे सर्वाशा परिपूरक चक्रस्वामिनी गुप्तयोगिनी कामाकर्षिणी बुद्ध्याकर्षिणी अहंकाराकर्षिणी शब्दाकर्षिणी स्पर्शाकर्षिणी रूपाकर्षिणी रसाकर्षिणी गंधाकर्षिणी चित्ताकर्षिणी धैर्याकर्षिणी स्मृत्याकर्षिणी नामाकर्षिणी बीजाकर्षिणी आत्माकर्षिणी अमृताकर्षिणी शरीराकर्षिणी त्रिपुरेसी सर्वसंक्षोभण चक्रस्वामिनी गुप्ततरयोगिनी अनंगकुसुमे अनंगमेखले अनंगमदने अनंगमदनातुरे अनंगरेखे अनंगवेगिनी अनंगांकुशे अनंगमालिनी त्रिपुरसुन्दरी सर्वसौभाग्यदायक चक्रस्वामिनी संप्रदाय योगिनी सर्वसंक्षोभिणी सर्वविद्राविणी सर्वाकर्षिणी सर्वाह्लादिनी सर्वसम्मोहिनी सर्वस्तंभिनी सर्वजृंभिणी सर्ववशंकरी सर्वरंजनी सर्वोन्मादिनी सर्वार्थसाधिनी सर्वसंपत्तिपूरिणी सर्वमंत्रमयी सर्वद्वन्द्वक्षयंकरी त्रिपुरवासिनी सर्वार्थसाधक चक्रस्वामिनी कुलयोगिनी सर्वसिद्धिप्रदे सर्वसंपत्प्रदे सर्वप्रियंकरी सर्वमंगलकारिणी सर्वकामप्रदे सर्वदुःखविमोचनी सर्वमृत्युप्रशमनी सर्वविघ्ननिवारिणी सर्वांगसुन्दरी सर्वसौभाग्यदायिनी त्रिपुरा श्रीः सर्वरक्षाकर चक्रस्वामिनी निगर्भयोगिनी सर्वज्ञे सर्वसिक्ते सर्वैश्वर्यप्रदायिनी सर्वज्ञानमयी सर्वव्याधिविनाशिनी सर्वाधार स्वरूपे सर्वपापहरे सर्वानन्दमयी सर्वरक्षा स्वरूपिणी सर्वईप्सितार्थप्रदे त्रिपुरमालिनी सर्वरोगहर चक्रस्वामिनी रहस्ययोगिनी वशनी कामेश्वरी मोदिनी विमले अरुणे जैनी सर्वेश्वरी कौलिनी त्रिपुरा सिद्धे सर्वसिद्धिप्रद चक्रस्वामिनी अतिरहस्य योगिनी बाणिनी चापिनी पाशिनी अंकुशिनी महाकामेश्वरी महावज्रेश्वरी महाभगमालिनी त्रिपुरांबिके सर्वानंदमय चक्रस्वामिनी परापर रहस्य योगिनी महाकामेश्वरी महाश्रीचक्रनगर साम्राज्ञी महाराजराजेश्वरी प्रताप भारती परब्रह्मस्वरूपिणी नमस्ते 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 नमः सौः क्लीं ऐं श्रीं ह्रीं ऐं श्री विष्णु पंचायुध स्तोत्रम
स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोश्चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्थानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्ता तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिवृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरच्छोणितदिग्धधारां तं नन्दकं नाम हरेः प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षि शार्ङ्गं सदाहं शरणं प्रपद्ये इमं हरेः पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि तस्य पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छयापत्सु महाभयेषु इमं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः सचक्रशङ्खं सगदासि शार्ङ्गं पीताम्बरं कौस्तुभवत्सचिह्नं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः इति श्री विष्णुपञ्चायुधस्तोत्रं सम्पूर्णम्। अथ श्री कालभैरवाष्टकं देवराज सेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादि योगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षरशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं निक्वणन् मनोज्ञहेम किङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णकेशपाशशोभिताङ्गनिर्मलं काशिकापुराधिनाथ कालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं कराळदंष्ट्रभूषणं काशिकापुराधिनाथ कालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनं अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे फलश्रुतिः कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं नराध्रुवम् इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवत्कृतौ श्रीकालभैरवाष्टकं सम्पूर्णम्। ओम सूर्याकृते नमः केतराय नमः असतोमा सद्गमय तमसोमा ज्योतिर्गमय मृत्योर्मा अमृतङ्गमय उष्णो भगवान् शुचिरूपः हंसो भगवान् शुचिरप्रतिरूपः विश्वरूपं गृहिणं यातवेदसं हिरण्मयं ज्योतिरेकं तपन्तं सहस्ररश्मिः स्थितः वर्तमानः प्राणः प्रजानाम् उदयत्येष सूर्यः ओं नमो भगवते सूर्याय अहोवाहिनी वाहिन्यहोवाहिनी वाहिनी स्वाहा वयस्सुपर्णा ऊपते दुरिन्द्रं प्रियमेधा ऋषयो नाथमाना अपध्वान्त मूर्णुहि पूर्ति चक्षुर्मु मुक्त्यस्मान् निदेव बद्धान् पुण्डरीकाक्षाय नमः पुष्करेक्षणाय नमः अमरेक्षणाय नमः कमलेक्षणाय नमः विमलेक्षणाय नमः विश्वरूपाय नमः श्रीमहाविष्णवे नमः। हे स्वामिनाथ करुणाकर दीनबन्धो श्री पार्वतीश मुखपङ्कज पद्मबन्धो श्री शादिदेव गणपूजित पादपद्म वल्लीसनाथ मम देहि करावलम्बम् देवादिदेव नुतदेव गणाधिनाथ देवेन्द्रवन्द्य मृदुपङ्कज मञ्जुपाद देवर्षिनारद मुनीन्द्र सुगीतकीर्ते वल्लीसनाथ मम देहि करावलम्बम् नित्यान्नदान निरताखिल रोगहारिन् तस्मात् प्रदान परिपूरित भक्तकाम श्रुत्यागम प्रणववाक्य निजस्वरूप वल्लीसनाथ मम देहि करावलम्बम् क्रौञ्चासुरेन्द्र परिखण्डन शक्तिशूल पाशादिशस्त्र परिमण्डित दिव्यपाणि श्रीकुण्डलीश धृततुण्ड शिखीन्द्रवाह वल्लीसनाथ मम देहि करावलम्बम् देवादिदेव रथमण्डल मध्यवेद्य देवेन्द्रपीठनगरं दृढचापहस्तं शूरं निहत्य सुरकोटिभिरीड्यमान वल्लीसनाथ मम देहि करावलम्बम् हारादिरत्नमणियुक्त किरीटहार केयूरकुण्डल सतत्कवचाभिराम हे वीरतारकजयात्मरवृन्दवन्द्य वल्लीसनाथ मम देहि करावलम्बम् पञ्चाचरादिमनुमन्त्रितगाङ्गतोयैः पञ्चामृतैः प्रमुदितेन्द्रमुखैर्मुनीन्द्रैः पट्टाभिषिक्तहरियुक्तपरासनाथ वल्लीसनाथ मम देहि करावलम्बम् श्रीकार्तिकेय करुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्तं भक्त्या तु माम् अकलादरकान्तिकान्त्या वल्लीसनाथ मम देहि करावलम्बम् सुब्रह्मण्यकरावलम्बं पुण्यं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायान्ति सुब्रह्मण्यप्रसादतः। दक्षिणमुखाय पंचमुख हनुमते कराय वदनाय नारसिंहाय ओम खां ह्रीं हूं हौं फः सकल भीत प्रेत दमनाय स्वाहा। ओम अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्री सीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमद्हनुमान् कीलकं श्रीरामचन्द्र प्रीत्यर्थे रामरक्षास्तोत्रजपे विनियोगः शिरो मे राघवः पातु फालं दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रः प्रियश्रुति घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्निजित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटिं पातु शक्तिनी हनुमत्प्रभुः ऊरूरभूत्तमः पातु रक्षकुलविनाशकृत् जानुनी सेतुकृत्पातु जिङ्घे दशमुखान्तकः पादौ विभीषणश्रीरः पातु रामोऽखिलं वपुः।
भद्रं गङ्गे विश्वकामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्पष्टवागन्तस्तनोभिः यशेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्ष्यो परिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धत्तासि त्वमेव केवलं धत्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं कृतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूचानवशिष्यम् अवपश्चात्तारात् अवपुरस्तारात् अवोत्तरात्तारात् अवदक्षिणात्तारात् अवचोद्भात्तारात् अवाधरात्तारात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाभिदेशोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगति तन्वत्तो जायते सर्वं जगति तन्वत्तस्तिष्ठति सर्वं जगति तन्वयिलगमेष्यति सर्वं जगति तन्वयिप्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं जप्पादिपात्पदानि त्वं गुणत्रजातीतः त्वं अवस्थात्रजातीतः त्वं देहत्रजातीतः त्वं कालत्रजातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रजात्मकः वायोगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों गणादिं पूर्वपक्षार्य वन्दादिं तदनन्तरं परस्वारस्परतरः अद्धेरेन्दुरसितं तारेणरुद्धं एतत्तवमनुस्वरूपं गदारः पूर्वरूपं गदारो मध्यमरूपं अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सकंहितासन्धिः सैषागाणेश विद्या गणकऋषिः निजद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं वाजवं कुशधारिणं रतञ्जवरदं हस्तैर्विघ्नानं मूषकध्वजं रक्तल्लम्बोदरं शूर्पकण्डकं रक्तवासनं रक्तगन्धानुयुक्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तामुखं विदं देवं जगत्तारणमच्युतम् आविर्भूतं जगत्यादौ प्रकृतेः पुरुषात्मनं एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्यातपतये नमो गणपतये नमस्कृतपतये नमस्ते स्तुलम्बोदराय करन्दाय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतत् सर्वशेषयोगीते ब्रह्मपूजाय कल्पते सर्वविघ्नैर्न बाध्यते सर्वत्र सुखमेधते सपञ्चमहापापात्मुच्यते सायमधीजानोदिवसकृतं पापन्नाशयति सागरधीजानो रात्रिकृतं पापन्नाशयति सायं प्रातः प्रयुञ्जानो पापो पापो भवति सर्वत्राधीजानो परिघ्नो भवति ब्रह्मार्चकाममोक्षं च विन्दति इदं सर्वशीर्षवशिष्याय देयं यो यदि मोहात् दास्यति सपापीयान् भवति सहस्रावक्तराज्ञेयं कामपतीते तन्दपदेन साधयेत् अनेन गणपतिपरिषिञ्चति समाग्नि भवति चतुच्छामनश्चं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यान्न विभेति कदाचनेति यो नूर्वाङ्कुरैर्जगति सवैश्रवणोपमो भवति यो राजैर्जगति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण जगति स वाञ्छितफलमवाप्नोति यस्साध्यसमिद्भिर्जगति स सर्वल्लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वे भवति सूर्यग्रहे महानद्यां प्रतिभासन्निधौ वाजप्ला सिद्धवन्द्रो भवति महाविघ्नानात्मुच्यते महादोषानात्मुच्यते महापापानात्मुच्यते महाप्रत्यवागानात्मुच्यते स सर्वविद्भवति य एवं वेद भद्रं गण्डे विश्वजापदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्पष्टवागन्तस्तनोभिः यशेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्ष्यो परिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः रूपापि विघ्नाद्रिहन्त्री महादन्ति वक्त्रापि पञ्चास्यमान्या विधीन्द्रादिमृग्या गणेशाभिधाने विधत्तां श्रियं कापि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्या हृदि द्योतते मे मुखान्निस्सरन्ते गिरश्चापि चित्रं मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहं महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालं यदा सन्निधानं गता मानवा मे भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे यास्ते तमीडे पवित्रं पराशक्तिपुत्रम् यथाभ्यस्तरङ्गालयं यान्ति तुङ्गाः तथैवापदः सन्निधौ सेवतां मे इति वोर्मिपङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे रुहन्तं गिरौ मन्निवासे नरायेधिरूढाः तदा पर्वते राजते तेधिरूढाः इति वब्रुवन् गन्धशैलाधिरूढः स देवो मुदे मे सदा षण्मुखोऽस्तु महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनातिं हरन्तं शयामो गुहन्तं लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसञ्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशं रणद्धं सखे मञ्जुलेत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरै भासमानां वणत्किङ्किणी मेखला शोभमानां लसद्धेमपट्टेन विद्योतमानां कटिं भावये स्कन्दते दीप्यमानां पुलिन्देशकन्या भोगतुङ्गस्तनालिङ्गनासक्तकाश्मीररागं नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागं विधौ क्लुप्तदण्डान् स्वलीलाधृताण्डान् निरस्ते भषण्डान् विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्प्राणशौण्डान् सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदाषण्मृगान्ताय स्युः समुद्यन्त एव स्थिताश्चेत् समन्तात् सदा पूर्णबिम्बाः कलङ्कैश्च हीनाः तदा त्वन्मुखानां मृगे स्कन्दसाम्यं स्फुरन्मन्दहासैः सहंसानि चञ्चत्कटाक्षावलीभृङ्गसङ्कोज्ज्वलानि सुधास्यन्ति बिम्बाधराणि शसूनो तवालोकये षण्मुखाम्भोरुहाणि विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यन्ति द्वादशस्वीक्षणेषु मयीषत्कटाक्षस्य कृत्पातितश्चेत् भवेत् ते दयाशीलकानामहानिः सुताङ्गोद्भवो मेसि जीवेति षड्धा जपन्मन्त्रमीशो मुदा जिघ्रतेयान् जगद्भारभृद्भ्यो जगन्नाथतेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः स्फुरद्रत्नकेयूरहाराभिरामः चलत्कुण्डल
जलश्रीलसद्गण्डभागः कटौ पीतवासाः करे चारुशक्तिः पुरस्तान् ममास्तां पुरारेस्तनोजः इहाया हि वत्सेति हस्तान्तसाया वयत्यादराक्षङ्करे मातुरङ्गात् समुत्पत्यतातं श्रयन्तं कुमारं हराश्लिष्टगात्रं भजे बालमूर्तिं कुमारेश सूनो गुहस्कन्दसेनापते शक्तिपाणे मयूराधिरूढ कुलिन्दात्मजाकान्तभक्तार्तिहारिन् प्रभोतारकारे सदा रक्ष मां त्वं प्रशान्तेन्द्रिये नष्टसंज्ञे विचेष्टे कपोद्गारि वक्त्रे भयोत्कम्पि गात्रे प्रयाणोन्मुखे मय्यनाथे तदानीं कृतं मे दयालो भवाग्रे गुहत्वं कृतान्तस्य दूतेषु चण्डेषु कोपात् दहच्छिन्धिभिन्धीति मां तर्जयत्सु मयूरं समारुह्य माभैरिति त्वं पुरःशक्तिपाणिर्ममाया हि शीघ्रं प्रणम्या सकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारं न वक्तुं क्षमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागप्युपेक्षा सहस्राण्डभोक्ता त्वया शूरनामा हतस्तारकसिंहवक्त्रश्च दैत्यः ममान्तर्हृदिस्थं मनःक्लेशमेकं न हंसि प्रभो किं करोमि त्वयामि अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्त्वदन्यं न याचे भवद्भक्तिरोधं सदा क्लुप्तबाधं ममाधिं द्रुतं नाशयो मासु तत्त्वम् अपस्मारकुष्ठक्षयाशः प्रमेहज्वरोन्मादगुल्मादिरोगा महान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात्तारकारे द्रवन्ते ऋषिस्कन्दमूर्तिश्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्चरित्रं करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तुलीना ममाशेषभावाः मुनीनामुताहो नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः नृणामन्त्यजानामपि स्वार्थदाने गुहाद्देवमन्यं न जाने कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वाथ नारी गृहे ये मदीयाः यजन्तो नमन्तस्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमार मृगाः पक्षिणो दंशकाये च दुष्टाः तथा व्याधयो बाधकाये मदङ्गे भवच्छक्तितीक्ष्णाग्रभिन्नाः सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल जनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ अहं चाति बालो भवान् लोकतातः क्षमस्वापराधं समस्तं महेश नमः केकिने शक्तये चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु जयानन्द भूमन् जयापारधामन् जयामोघकीर्ते जयानन्दमूर्ते जयानन्द सिन्धो जयाशेषबन्धो जयत्वं सदा मुक्तिदानेश सूनो भुजङ्गाख्यवृत्तेन क्लुप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलत्रं धनं दीर्घमायुः लभेत् स्कन्दसायुज्यमन्तेन रसः सिंहासनेशी ललिता महाराज्ञी महांकुशा चापिनी त्रिपुरादेव महात्रिपुरसुन्दरी सुन्दरी चक्रनाथ साम्राज्ञी चिकनीतः चित्तेश्वरी महादेवी कामेशी परमेश्वरी कामराजप्रिया कामकोटिका चक्रवर्तिनी महाविद्या शिवानगौरवः सर्वमानः पुरनाथ आम्नाजनाथ सर्वां नारीवासिनी सुन्दरनायिकादेवी पञ्चविंशतिनामभिः सुवन्ति महाभागां ललितां परमेश्वरीं ललितामेश्वरी यवलिकामातुः ते प्राप्नुवन्ति सौभाग्यम् अस्तौ सिद्धि मध्यः शरज्योत्स्ना शुद्धां शिशिरजटाचूटमुखं वरत्रासत्राण स्फटिकपुटिका पुस्तककरां सकृन्नत्वा कथमिव सदां सन्निधत्ते मधुक्षीरद्राक्ष मधुरिमधुरीणाः फलितयः रवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतिं विरिञ्चिः प्रेयस्याः तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विद्धति सतां रञ्जनममी सवित्रीभिर्वाचां शिशिमणिशिलाभङ्गरुचिभिः वसिन्याद्याभिस्त्वां सहजननि सञ्चिन्तयति यः स कर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः ध्यायेत् रत्नपीठे शुकलकपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिसरोजे शिशिकलधरां वल्लकीं वादयन्तीं कल्हाराबद्धमालां नियमितविलसच्चूलिकां रक्तवस्त्रां मातङ्गीं शङ्खपत्रां मधुमदविवशां चित्रकोद्भासिफालाम् आराध्यमातश्चरणाम्बुजेते ब्रह्मादयो विस्तृतकीर्तमायुः अन्ये परं वा विभवं मुनीन्द्राः परां श्रियं भक्तिपरेण चान्ये नमामि देवीं नवचन्द्रमौलेः मातङ्गिनी चन्द्रकलावतंसाम् आम्नाय प्राप्ति प्रतिपादितार्थं प्रबोधयन्तीं प्रियमादरेण विरम्भदेवस्थिरमौलिरत्नैः विराजितं चरणारविन्दम् आकृत्रिमाणं वचसां विशुक्लां पदां पदं शिक्षितनूपुराभ्यां कृतार्थयन्तीं पदवीं पदाभ्याम् आस्फालयन्तीं करवल्लकीं तां मातङ्गिनीं सत्हृदयां धिनोमि लीलाशुकां शुद्धनितं बिम्बां तालीदलेनार्पितकर्णभूषां माध्वीमदोद्धूर्णितयत्नपद्मां घनस्तनीं शम्भुवधूं नमामि कटिलताकान्तिमनक्षभूषां चिरेण लक्ष्म्यां नवरोमराज स्मरामि भक्त्या जगतामधीशे परित्रयाक्षं तममच्छमम्ब नीलोत्पलां शुश्रियमावहन्तं काञ्चाकटाक्षे कमलाकराणां कदम्बमालाञ्चितकेशपाशं मातङ्गकन्ये हृदि भावयामि ध्याये हमारक्तकपोलबिम्बं बिम्बाधरम्यस्तरलामरम्यमालोललीलालकमायताक्षं मन्दस्मितं ते वरं महेशी स्तुवेन्वहं शङ्करधर्मपत्नी मातङ्गिनीं वागधिदेवतां सुवत्ये भक्तियुता मनुष्याः परां श्रियं नित्यमुपाश्रयन्ति मरत्र कैलासतले वसन्ति Saraswati, yes, we are going to touch the part like what I have been reading. Ain, close your eyes and repeat. Ain, Vada Vada, Vagwadini, Swaha. Now put your hand on the top of your forehead like this and touch with the ring finger. Again say Ain, Vada Vada, Vagwadini, Swaha. Now touch between the eyebrows with your ring finger. Ain, Vada Vada, Vagwadini, Swaha. Now touch your throat with your hand. Ain, Vada Vada, Vagwadini, Swaha. Now touch your heart. You need to use right hand. You're always using left hand. Okay, right hand. Ain, Vada Vada, Vagwadini, Swaha. Whoever closes the eyes when they recite the mantra, they get more power. If you open the eyes, you get less power. Say Ain, Vada Vada, Vagwadini, Swaha. Touch the lower abdomen, the place below the navel. Touch that and then repeat around. Close your eyes. Ain, Vada Vada, Vagwadini, Swaha. Now touch your back. And repeat after me, close your eyes. Ain, Vada Vada, Vagwadini, Swaha.